ऊर्ध्वने च नमो अग्र्याय च प्रथमाय च नमो गिराय च नमः शीभ्याय च नमः पूर्व्याय च वसन्याय च नमः याय च शीभ्याय च नमो दैत्याय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमः न्याय च बुद्धियाय च नमः न्याय च न्याय च लभ्याय च नमः कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुरताय च नमः च विन्दते च नमः वरुचिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च